अवधूतचिन्तन श्रीगुरुदेवदत्त घोरकष्टोद्धारणस्तो श्रीपाद वल्लभ त्वं सदैव श्रीदत्तस्मान् पाहि देवादिदेव भावग्राय क्लेशहारी सुकीर्ते घोरकष्टात् दुद्धरास्म नमस्ते त्वं नो मात्वा त्वं पितात् क्षेमं कृत् सद्गुरुस्तवम् त्वं सर्वस्वं न प्रभो विश्वमूर्ते घोरात् कष्टात् उत्थरास्तान्नमस्ते पापं तापं व्याधिमादिं च दैन्यम् भीतिं क्लेशं त्वं हराशु त्वदन्यं त्रातारन्नो वीक्षम् इशारस्तजुते घोरात् कष्टाद्मानमस्ते नान्यस्त्राता नापिता न भर्ता त्वतो देवत्वं शरण्योकहर्ता पूर्वात्रेयानुग्रह पूर्णराते घोरात् कष्टाद् उद्धरास्मानमस्ति धर्मे प्रतिं सन्मति देव सत्साङ्गाप्तिं देहि भुक्तिं च मुक्तिम् भावासक्तिं चाखिलानन्दमूर्ते घोरात् कष्टात् उद्धरासां नमस्ते श्लोकपञ्चकमेत्यदु लोकमङ्गलवर्धनं प्रपठे नियत्तो भक्त्या स श्रीदत्त भवेत् इति श्रीत्वासुदेवाणं सरस्वतीकृतं घोरकष्टोद्धरणस्तोत्रं गुर सम्पूर्णम् अवधूतचिन्तनश्रीगुरुदेवदत्त